हरिः ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न भूखा विश्ववेदाः स्वस्ति नः अन्तरिक्षयो हरिशनीमि स्वस्ति नो बृहस्पतिर्दधातु ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले अस्मिन् सन्निधं कुरु देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यतो देहि विदोषहि सर्वबाधाविनिर्मुक्तो धनं धान्यं सान्वितं मनुष्यो मत्प्रसादेन भविष्यति न संशयः येन ततो बलिराजः दानवेन्द्रो महाबलः तेन त्वां वक्ष्यामि रक्षेमाचलमाचलः कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदया गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यं शाश्वतः शान्तो व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमाप्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदायिने तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धुश्च ज्ञापनं सारसम्पदः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्पन्नात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथ मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादेरनादिष्ट गुरु परमदैवतम्